श्रीपितृस्तोत्रं रुचिरुवाचा नमस्येऽहं पितॄन् भक्त्या एव देवताः देवैरपिः हि तर्प्यन्ते श्राद्धेषु स्वधोत्तरैः नमस्येहं पितॄन् स्वर्गे ये तर्प्यं ते महर्षिभिः ्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभिप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैरुपहारैरनुत्तमैः नमस्येहं पितॄन् भक्त्या ए्यन्ते गुह्यपैर्थिवी तन्मयत्वेन वाञ्छद्भिरुद्धिर्याकीं परां नमस्येऽहं पितृन्मार्यैरर्चन्तं ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टालोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरक्ष्यं ते भुवि ये सदा वाञ्छिताभीष्टलाभाया प्राजापत्यप्रदायिनः नमस्येऽहं पितृन्ये वैतर्प्यं तेऽरन्यवासिभिः ैः श्राद्धैर्यताहारैस्तपो निर्धूतकल्मषैः नमस्येऽहं पितॄन्विप्रैर्नैष्टिकैर्थर्मचारिभिः हे संयतात्मभिर्नित्यं सन्तर्प्यं ते समाधिभिः नमस्येहं श्रार्थैराजन्यस्तर्पयन्ति यान् काव्यैरशेषैर्विधिवल्लोकद्वयफलप्रदान् का नमस्येऽहं पितृन्वैश्यैरर्च्यं ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येहं पितृन् श्रार्थे सूत्रैरपि च भक्तितः सन्तार्प्यं ते जगत्कृष्णं नाम्नाख्याता सुकालिनः नमस्येहं ना पितॄन् श्रार्थे पाताले ये महासुरैः सन्तर्प्यं ते सुधाहारास्यक्तदम्भमदै सदा मस्येऽहं पितॄन् श्रार्थैरक्ष्यन्ते यै रसाले भोगैरसेशैर्विधिवन्नागैः कामानभिप्सुभिः अस्येहं पितॄन् श्राद्धै सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्रा भोगसम्पत्समन्वितैः पितृर्नमस्ये निवसन्ति साक्षात् ते देवलोके दमहीतले वा तथान्तरिक्षे च सुरारि पूज्या ते मे प्रतीच्छं तु मनोपनीतम् पितृर्नमस्ये परमार्दभूता ये वै विमाने निवसन्त्यमूर्ताः यजन्तियानस्तमयैर्मनोभिर्योगीश्वराः क्लेशविमुक्तिहेतून् पितृर्नमस्ये दिव्ये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रधानशक्ताः सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु ्यं तु तेऽस्मिन् मिपतः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य यैरश्मिषु येर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यं तु तेस्मिन् पितरोन्नतो यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषाच तृप्तिर्ये भुजं ते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यं तु तेस्मिन् पितरोन्नतो यैः एकड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्यै सम्प्रीणितास्ते मुदमत्रयान्तु काव्यान्यशेषानि च तेषां मम पूजितानाम् ं च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुजोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेच्छामा सान्तपूज्य भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोत्र तुष्टम् पूज्या द्विजानां कुमुदेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विसाम्ये कनकावदाता नीलीप्रभासूद्रजनस्य ये च तेस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदा तदाग्निहोमेन च यान्ति तृप्तिं सदापि तृप्य प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोरश्नन्ति काव्यानि सुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यं तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः ं सी भूतान्यसुरांस्तथोग्रा निर्नाशयं तु त्व प्रजानाम् आद्यासुराणामरि स पूज्यास्तृप्यं तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निस्वात्ता बर्हिषदा ज्यपाः सोमपास्तदा व्रजं तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पितामया अग्निस्वात्ताः पितृगणः प्राचीं रक्षन्तु मे दिशं तथा बर्हिषदः पां तु यां याम्ये पितरः सदा प्रतीचीमाजपास्तद्वतु दीक्षीमपि सोमपाः रक्षो भूतपि सा चेप्यस्ततैवा सुरदोषतः सर्वतः पितरो रक्षां पूर्वं तु मम नित्यसः विश्वो विश्वभृगाराद्यो धर्मो धन्यः सुबाननः भूतिदो भूतिकृद्भूतिः पितॄणाम्ये गणान वा कल्याणः कलयदः कर्ता कल्यः कलयतराश्रयः कलयता हेतुरनगः षडिमेते गणास्मृताः वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा तदा धाता सप्तैते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबलः गणः पञ्च तथैवैते पितॄणां पापनाशनाः सुकथोदनदश्च भूतिदः कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणायैर्व्याप्तमखिलं जगत् तयेवात्र पितृगणास्तुष्यं तु च मदाहितम् पुराणे ऊननवतितमोऽध्याये रुचिकृतपितृस्तोत्रं सम्पूर्णम्